तस्मादजायत अर्घस्नानं समर्पयामि अर्घस्नानन्ते सद्योदक स्नानं समर्पयामि गणेशाम्बिकाभ्यां नमः हरि ओम जल से अर्घस्नानान्ते सद्योदक स्नानं समर्पयामि गणेशाम्बिकाभ्यां नमः पंचामृतः पंचनद्याः सरस्वतीमापयन्ति सहस्रोषः सरस्वती तु पंचदा स्वदेशे भवचरितः पंचामृतस्नानं समर्पयामि गङ्गणपतये नमः सर्वेभ्यो देवेभ्यो नमः पंचामृतस्नानं समर्पयामि ॐ गणेशाम्बिकाभ्यां नमः पंचामृतस्नानं समर्पयामि ॐ पयोदधिघृतं मधु च शर्करा समायुक्ते पंचामृतं मया नीतं पयोदधिघृतं मधु शर्करा च समायुक्ते स्नानार्थं प्रतिक्रियतां पंचामृत स्नानं समर्पयामि पंचामृत स्नानान्ते सद्योदक स्नानं जलं समर्पयामि गणेशाम्बिकाभ्यां नमः स्नानान्ते सद्योदक स्नानं जलं समर्पयामि हरि ओम उपवस्त्रम् ॐ जो वासुवासा परिवीत्यागत सावूत्रेण भवतं धीरसाः तवयोन्नयति स्वाध्यो मनिषः देव्यन्तः शीतवातो शत्राणां लज्जानां लक्षरणं परं देहालङ्करणं धृत्वा वस्त्रमतः शान्ते प्रियक्षमे वस्त्रम् उपवस्त्रं समर्पयं वस्त्रान्ते आचमनीयं जलं समर्पयामि यज्ञभूमि ॐ नवभीष्टन्तभिर्युक्तं त्रिगुणं देवतामयम् उपवीतमया देव गृहाणगणनायकः यज्ञोपवीतं समर्पयामि गणेशाम्बिकाभ्यां नमः ॐ सर्वेभ्यो देवेभ्यो नमः यज्ञोपवीतं समर्पयामि ॐ यज्ञोपवीतं परमां पवित्रं प्रजापते अतिसहजां पुरुषदात् आयुष्मघनं व्रजमाञ्जसभ्रं यज्ञोपवीतं परमस्तु तेजः यज्ञोपवीताञ्जयाचमनीयं जलं समर्पयामि लालचन्दनं तं त्वं कामनादेव्यं कामने कामसम्भवं त्वं त्वमेनार्जिता देव अतः शान्ति प्रियक्षमे रक्तचन्दनं समर्पयामि हल्दी हरिद्रामर्जितं देवो सुखसौभाग्यदायिने तस्मात् त्वं पूज्यं मित्र सुखशान्ति प्रियक्षमे सिन्दूर सिन्दूरं शोभनं रक्तं सौभाग्यं प्रियवर्धनं सकदां मोक्षदं चैव सिन्दूरं प्रतिगृह्यताम् अक्षतास्या सरश्रेष्ठा कमकमक्ता सुशोभिता मया निवेदिता भक्ताय गृहाण परमेश्वरः माल्यादेन सुगन्धेन हेमालत्यादेन मयि प्रभो मयानि तानि पुष्पाणि पूजां प्रतिगृह्यताम् पुष्पं समर्पयामि औषधेर्धिमादधवां पुष्पवदेः पशुपर्यस्वाहा एरीमधारितवरिरोधरापाय पुष्पमाल्यां समर्पयामि
नमो विद्मने च कविजने च नमो पर्वणे च परथिने च श्रिताय श्रितसेन्याय हरण्याय गौरम्भ्याय च बिल्वपत्रं समर्पयामि श्रीगणेशाम्बिकाभ्यां नमः। ॐ चण्डात् प्रोहन्ते पुरुषा पुरुष्मरेः एरवाधुरे ऋतनशस्रेण सतेन च समे अमङ्गलानां च समनेनां सर्वसिद्धिनरीसपनं धन्ये मर्पेयहं समेशभं समीपत्रं समर्पयामि गणेशाम्बिकाभ्यां नमः। अवीरं च जलालं च वाचन्दनमेव च अवीरेण समर्जिता देवा अतः शान्ते प्रियक्षमे अवीरगुलालं समर्पयामि इत्र। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिं बन्धनात् मृत्युमुच्छीयमामृतात् सुगन्धिद्रव्यं समर्पयामि गणेशाम्बिकाभ्यां नमः। सर्वेभ्यो देवेभ्यो नमः। धूपम् आघ्रापि हरिः ॐ साज्यं च हरिः हरिः ॐ हरिः ॐ दिवाय दिवा उदयाय दिव दिवा देवानः जगन्दन विद्वान् पुमां पुमां सम्परिपादवीशद्रव्यं समर्पयामि गणेशाम्बिकाभ्यां नमः। वनस्पतिः सद्भूतो गन्धादयो गन्धत्रमहाघ्रेया सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। धूपमाघ्र्यापि गणेशाम्बिकाभ्यां नमः। सर्वेभ्यो देवेभ्यो नमः। सिद्धबुद्धिरहिताय श्रीमन्महागणाधिपतये नमः। ॐ ब्राह्मणोऽस्य मुखमासीद वाहुराजन्याः कृत ऊरुपदमाभ्यां गन्धद्र अजायत धूपमाघ्र्यापि कदली गर्भसम्भूतं कर्पूरं तु प्रतिपादितम् आरार्धिक्य अहं कुर्वे तस्मै परतो भवः दीपम्। ॐ साध्यं च बल्पं संयुक्तं वहिन्यानां योजिता मया दीपं गृहाण देवेशि त्रयोदशमिदापहं सर्वेभ्यो देवेभ्यो नमः। हरिः ॐ कदली गर्भसम्भूतं कर्पूरं तु प्रतिपादितम् आराधिक्य अहं कुर्वे तस्मै वरदो भवः दीपं। हरिः ॐ ज्वालामालिन्येन हरिः ॐ कदली गर्भसम्भूतं कर्पूरं तु प्रतिपादितम् आराधिक्य अहं कुर्वे तस्मै वरदो भवः दीपं दर्शयामि गणेशाम्बिकाभ्यां नमः। प्रत्यक्षो दीपं दर्शयामि जले शीतले कर्णं नैवेद्यं हस्तौ प्रक्षालयत नैवेद्यं नाभ्य। ॐ साध्यं च वरदं संयुक्तं वहिन्यानां योजिता मया दीपं गृहाण देवेशि त्रैलोक्य वेदापहं हस्तौ प्रक्षालयत। हाँ बोले हो क्या नैवेद्यं नाभ्यायासीदन्तरिक्षगुं विष्णोर्जौः शमवर्तत पदमाभ्यां भौमिदीर्षाद्रोतस्थिता लोकां कल्पयन्
सर्गराजस्वयुक्तं साधनचक्तमम्म उपाहारं समायुक्तं नैवेद्यं निवेदयामि गणेशाम्बिकाभ्यां नमः नैवेद्यं निवेदयामि ॐ सर्गराघाटघाट्यानि तदशीलकृतानि च आहारं भक्षभोज्यं च नैवेद्यं निवेदयामि गणेशाम्बिकाभ्यां नमः सिद्धवतिसहिताय श्रीमन्नमहागणाधिपतये नमः नैवेद्यं निवेदयामि मध्ये उत्तराभूषणम् आचमनीयं पुनरावृत्य आचमनीयं जलं समर्पयामि सर्वेभ्यो देवेभ्यो नमः ताम्बूलं यत्पुरुषेण विखादेवाः यज्ञवतनवतं वतनवसन्तोषाचेदाज्यम् तेष्मिधमा शरदधविः ताम्बूलान्ते मोक्षुद्ध्यार्थे आचमनीयं जलं समर्पयामि गणेशाम्बिकाभ्यां नमः अथ प्रार्थनापूर्वकं नमस्कारं हरियम् ॐ विघ्नेश्वराय वरदाय सदाप्रियाय लम्बोदराय सकलाय जगद्धिताय नागानिदाय हृदयाज्ञविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते भक्तार्थिनाशाय पराय गणेश्वराय सर्वेश्वराय सुभदाय सुरेश्वराय विद्याधराय विकटाय च वामिनाय भक्तप्रसन्नवरदाय नमो नमस्ते नमो नमस्ते स्फटिकाप्रभाय सुतेश्वराय सुमङ्गलाय सुपाशहस्ताय दशासनाथाय जलाधिनाथाय नमो नमस्ते अवाम्बते नमः वर्णायै नमः कर्षाधिष्ठादिदेवताभ्यो नमः सर्वेभ्यो आवाहितदेवताभ्यो नमः प्रार्थनापूर्वकं नमस्कारं करोमि अनया पूज्याः गणेशाम्बिका प्रीयन्तां नमः ॐ गणेशाम्बिकाभ्यां नमः शुरू करा शुरू करा खड़े हो हरि ओम सर्वेभ्यो देवेभ्यो नमः ओम सहस्रशीर्षः मूर्धः सहस्राक्षः सहस्रपादशभूमिगं सर्वसमृतवतिष्ठादिशाङ्गलम् उरुगेदगं यजभूतं यच भाव्यम् उतामृतत्सयेशानो यदन्देनातिरोत् एतावानस्य महिमा तु जायस्य पूर्वः पादस्यां पादोषेह भवगुन् पादस्य विश्वाभूतानि त्रिपदस्यामृतं त्रिवेदादूर्धवैम उदयपूरुषः पादोषेह भवत्पुनः ततो विश्वाङ्ग व्याक्रमस्य नादसने अभिततभिराजजायत विराजो अधिपूरुषः स जातो अन्तर्स्यात् भूमिमथो पुरः हरि ओम ॐ तस्माद् सर्वभूतामृतां मृगदाज्यं मा पशु सचक्रेवायभ्य नारायणाग्रामाय तस्माद् सर्वभूतरिज सामान्य जजिरे छन्दः गङ्गे जजिरे तस्माद् जायत तस्मात् स अजायन्त एके च भयादतः गावः जजिरे तस्मात् जात अथावया तं यज्ञं वैद्येन प्रोक्षण पुरघं जातमैकृताः तेन देवाः अयजन्त साध्याधिशयस्य यद् पुरघं यद् कथिताप्य कल्पयनं मुखं इव स्यादित्
किं बाहु किमौ रूपादा उच्येति ब्राह्मणोऽस्य मतमासीद बाहुराजन्यागतौ रूपधमाभ्यम् वंशोऽग्रो अजायता चन्द्रमा मनसो जाता चक्षुः सूर्यो अजायता सहस्राद्वादश प्राणाय समगर्भग्नेरजायता नाभ्यायासिदन्तरिक्षगं कृष्णाद्यौः समवर्ततपदमाभ्यां भूमिशिरसा द्रोतस्तथा लोकं कल्पयन् यत पुरुषेण विघादेवा यज्ञवतन वसन्तो स्यासेदज्जम्मा ग्रीष्मैकमासरद्धवीचताशयाः परिपरिधयात्रात्रे सप्तसमिधा कृता देवाः यज्ञं तनवानम् अधवनं वर्गं सम्यकेन यज्ञमयजन्त देवस्थाने धर्माणि मृतमान्यासन्नाते अनाघं महिमानाः सजन्मयित्राः पूर्वे सध्यासन्ति देवाः ओम सर्वेभ्यो आवाहित प्रतिष्ठित देवताभ्यो नमः सोत्सोपचारः पूजनं समर्पयामि अथ प्रधान संकल्पः हरि ओम श्री जगदम्बिकायै नमः हरि ओम ओम विष्णुः श्रीमद्भागवतो महापुरुषस्य विष्णुराज्य प्रवर्तमानस्य ब्राह्मणहरेः द्वितीय प्राराधे श्री श्रीद्वाराकल्पे वैवस्यतो मनवन्तरे अष्टाविंशतितमे युगे कलियुगे कलिप्रथम चरणे जम्बूद्वीपे भूर्लोके भरतखण्डे भारतवर्षे आर्यावतैकदेशान्तर्गदेशे भागीरथ्याम् उत्तरतटेयां नर्मदायां दक्षिणतटेयां मध्यप्रदेशराज्यान्तर्गतरेवा मण्डलमोगन् जिलाशेषार्थनामके संवत्सरे शरदृतमाङ्गल्यवृतमासोक्तमासे आश्विनमासे शुभे शुक्लपक्षेयां पञ्चम्यां तिथौ शनिवासरे हे सूर्य दक्षिणयने कन्या राशि स्थितेषु गृहेषु सहस्रेवं ग्रहगुणविशेषाणविशिष्टायामः कायिक वाचिक मानसिक संसार्गिक चतुर्विधिपापक्षय पूर्वकमाध्यात्मिकादिदैविकादिभौतिक त्रिविधा तापानिर्मित्यर्थामाश्रुतिस्मितपुराणम् फलप्राप्ति काम अद्य कश्चित् गोत्रपन्न अमुक नाम्नः ममात्मनं मम अद्य अस्मिन् प्रातःकालीन समये फलप्राप्ति काम आदौ मम सुकुटुम्बस्य सुपरिवारस्य सर्वविधबाधादिनिमित्तपूर्वकं धनधान्यसमृद्ध्यर्थं तृतीयस्य पुराणोक्तफलप्राप्त्यर्थं धर्मार्थकाममोक्ष चतुर्विधपूजापसिद्धिद्वारा अद्यः श्रीदुर्गादेव्याः षोडशोपचाराभिधीसहितावाहनं पूजं च महं करिष्ये जागृतौ दूरे उदयति देवं ततो तथैव तिरङ्गं ज्योतिषं ज्योतिरेकम् तन्मे मनाशिव संकल्पमास्तु चला दे ना अब सीधा रखो सीधा सीधा